तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। द्विगोर्लुगनपत्ये इत्यनन्तरं गोत्रे लुगचि इति सूत्रम्। गोत्रे अलुक् अचि अजादौ प्राग्दीव्यतीये विवक्षिते गोत्रप्रत्ययस्य अलुक् स्यात् इति। गोत्रे लुगचि इति बालमनोरमायाम् अलुग् इति छेदः। गोत्रे अलुक् इति पदच्छेदः। प्राग्दीव्यतः इत्यनुवृत्तेः प्रत्ययाधिकाराच्च प्राग्दीव्यतीये प्रत्यये इति लब्धम्। प्राग्दीव्यतोऽण् इति प्राग्दीव्यतः इति अनुवर्तते। प्रत्ययः परश्च इति प्रत्याधिकारः अस्ति। अतः प्राग्दीव्यतीये प्रत्यये इति विवक्षितम्। प्राग्दीव्यतीये प्रत्यये अस्मिन् सूत्रे अचि इति सप्तम्यन्तमपि अस्ति। अतः अचि प्राग्दीव्यतीये प्रत्यये इति जातम्। अचि प्राग्दीव्यतीये इति अचि इति विशेषणं भवति, प्राग्दीव्यतीये इति विशेष्यं भवति। अतः यस्मिन् विधिस्तदादावल्ग्रहणे इति परिभाषया अजादौ प्राग्दीव्यतीये प्रत्यये विवक्षिते। अत्र विषयसप्तमी वर्तते, विवक्षिते इति उक्तं। नाम चिकीर्षिते, कर्तुमिष्टे सति इति, न तु परे। अ, इदानीमेव अजादिः भवेदिति नास्ति। अग्रे अजादिः अवश्यं यदि भविष्यति, इदानीमेव तत्र गोत्रप्रत्ययस्य अलुक् भवति इति तस्य तात्पर्यम्। अतः विषयसप्तमी सप्तमी अत्र स्वीकृता, न तु परसप्तमी इति। परसप्तम्याः स्वीकारे कः दोषः इति बालमनोरमायाम् अग्रे स्पष्टं भविष्यति। इदानीं विषयसप्तमी वर्तते, नाम अजादौ प्राग्दीव्यतीये प्रत्ययविषये, प्राग्दीव्यतीये विषये इति तात्पर्यम्। इदानीम् उदाहरणमस्ति गर्गाणां छात्राः, गर्गाणां छात्राः, गार्गीयाः इति भवति। अत्र गर्गाणां छात्राः इति कथम् इति इदानीं पश्यामः। गोत्रप्रत्ययस्य इति बालमनोरमायां गोत्रार्थकप्रत्ययस्य इत्यर्थः। गोत्रार्थे यः प्रत्ययः तस्य इति। लुकः प्रत्ययादर्शनत्वात् प्रत्ययस्य इति लब्धम्। गोत्रे इत्येव अस्ति, गोत्रप्रत्ययस्य प्रत्ययस्य इति अर्थः कथं प्राप्तः इति चेत् लुकः प्रत्ययादर्शनत्वात्। लुक् कस्य भवति? लुक् प्रत्ययस्य लुक् लुपः इति उक्तम्। अतः प्रत्ययस्यैव लुक् भवति इति कारणेन प्रत्ययः इति अर्थः स्वयमेव प्राप्तः। तर्हि गोत्रे यः प्रत्ययः अस्ति इति। अतः गोत्रे इत्युक्ते गोत्रार्थे यः प्रत्ययः अस्ति तस्य लुक् भवति, अलुक् भवति इति। अजादौ प्राग्दीव्यतीये प्रत्यये विवक्षिते गोत्रप्रत्ययस्य, पूर्वस्य गोत्रप्रत्ययस्य नाम गोत्रार्थकप्रत्ययस्य अलुक् भवति, लुक् न भवति इति तात्पर्यम्। उदाहरणं गर्गाणां
छात्राः इति अस्ति। वक्ष्यमाणोदाहरणविग्रहप्रदर्शनमिदं गर्गाणां छात्राः गार्गीयाः इति रूपं भवति। इदानीं गर्गस्य गोत्रापत्यं गार्ग्यः इति रूपम्। गर्गस्य गोत्रापत्यं गार्ग्यः। गर्गादिभ्यो यन् इति अग्रे सूत्रम् आगमिष्यति। नाम गर्ग गर्गकुले उत्पन्नः इति। अतः गर्गस्य गोत्रापत्यं नाम तृतीयापत्यम् आरभ्य गर्गस्य गोत्रापत्यम् इत्यर्थे गर्गादिभ्यो यन् इति सूत्रेण यन् प्रत्यये गर्ग यन् गर्गय आदिवृद्धौ गार्गय यस्य इति च आकारलोपे गार्ग्य इति रूपं भवति। गार्ग्यः। गर्गस्य गोत्रापत्यं गार्ग्यः। गर्गस्य गोत्रापत्यम् इत्यर्थे यन् प्रत्यये गार्ग्यः इति रूपं भवति। इदानीं बहुवचने नाम गर्गस्य गोत्रापत्यानि इति वर्तते। गर्गस्य गोत्रापत्यानि इति बहुवचने। बहुवचने तावत् तत्र गर्गस्य गोत्रापत्यानि इत्यर्थे इदानीं गार्ग्य इति प्राप्तमस्ति अग्रे जस् प्रत्यये। इदानीं यञञोश्च इति सूत्रमस्ति अग्रे। गोत्रे यौ यञिञौ तदन्तं यत् तस्य लुक् स्यात् तत्कृते बहुत्वे इति उक्तम्। अतः बहुवचने नाम गार्ग्यः गार्ग्यौ गर्गाः इति भवति। तत्र यन् प्रत्ययस्य लुक् भवति अतः गर्गाः इति रूपं भवति। इदानीं गर्गशब्दात् गर्गशब्दात् वृद्धाच्छः इति वृद्धाच्छः सः कस्मात् भवति? गर्गशब्दात् भवति वा गार्ग्यशब्दात् भवति वा इति प्रश्नः। यतो गर्गाः इति जातम् इदानीं। तर्हि कथं गर्ग इति मूलशब्दात् गर्गाणां छात्राः इत्यर्थे यः वृद्धाच्छः इति उच्यते सः छप्रत्ययः कस्मात् भवति? गर्ग इत्यस्मात् भवति वा गार्ग इत्यस्मात् भवति वा इति चेत् गर्ग इत्यस्मात् भवितुं नार्हति। यतोहि तत्र वृद्धसंज्ञा एव न भवति। वृद्धिर्यस्याचामादिस्तद्वृद्धम् इति उक्तम्। वृद्धसंज्ञा भवति चेत् आदौ वृद्धिवर्णः भवेत्। इदानीम् अत्र आदौ वृद्धिवर्णः नास्ति यदि गर्गशब्दात् क्रियते। अतः अत्र इदानीं किम् उक्तम्? अजादौ प्राग्दीव्यतीये विवक्षिते नाम वृद्धाच्छः इति सूत्रेण वयं छप्रत्ययं कर्तुम् इच्छामः। छप्रत्ययः भवति चेत् किं भवति? आजनेयेनीयः फढ ख च घां प्रत्यादीनां सूत्रेण ईयादेशो भवति। ईयादेशः भवति चेत् अजादिः प्राग्दीव्यतीयः प्राप्यते खलु। अतः अजादीये प्राग्दीव्यतीये विवक्षिते। इदानीम् एतावत्पर्यन्तं वृद्धाच्छः इति छप्रत्ययः न कृतः, परन्तु अग्रे छप्रत्ययं करिष्यामः। छप्रत्यये कृते ईयादेशं करिष्यामः। अतः अजादौ प्राग्दीव्यतीये विवक्षिते इति उक्तम्। तदा गोत्रप्रत्ययस्य अलुक् स्यात्। नाम गार्ग्य इति इदानीं गर्गादिभ्यो इन् प्रत्ययः कृतः खलु, तस्य इन् प्रत्ययस्य लुक् न भवति। तर्हि इदानीं गर्गाणां छात्राः इत्यर्थे कस्मात् तत्र छप्रत्ययो भवति इति चेत् गार्ग्यशब्दादेव भवति। अतः गार्ग्य इति इदानीं यञ् प्रत्ययस्य अत्र लुक् न भवति। अतः गार्ग्यशब्दात् उक्ते अर्थे नाम गर्गाणां छात्राः इत्यर्थे छप्रत्ययो भवति। छप्रत्ययः भवति चेत् गार्ग्य छ गार्ग्य छस्य ईयादेशे गार्ग्य ईय इति। तस्मिन् भविष्यति अजादौ। तस्मिन् नाम ईयादेशे भविष्यति नाम छप्रत्यये ईयादेशे भविष्यति। भविष्यति काले अजादौ परे नाम अग्रे कालान्तरे छप्रत्ययो भवति। छप्रत्ययानन्तरम् ईयादेशो भविष्यति इति भविष्यति अजादौ परे। यञञोश्च इति प्राप्तः लुक्
यञोश्च इति सूत्रेण यः प्राप्तः लुक् यथा गर्गाः इति तत्र लुक् प्राप्तं तद्वत् गर्गाणां छात्राः इत्यर्थे यदा वयं वृद्धाच्छः इति छप्रत्ययं कर्तुम् इच्छामः छप्रत्ययं कर्तुम् इच्छामश्चेत् छस्य इयादेशो भवति अजादिप्राग्दिव्यतीयः प्रत्ययः प्राप्यते अग्रे प्राप्स्यते तस्मिन् सन्दर्भे यञोश्च इति सूत्रेण गार्ग्य इत्यत्र यस्य यञ् प्रत्ययस्य यञोश्च इति सूत्रेण लुक् प्राप्तः सः लुक् न भवति इति गोत्रप्रत्ययस्य अलुक् स्यात् इति वदति अतः इदानीं गर्गाणां छात्राः इत्यर्थे गार्ग्य इत्येव अतः यतोहि लुक् न भवति अतः गार्ग्य ईय नाम च सय्यादेशे गार्ग्य ईय इति स्थिते इदानीं यस्येति च इति गार्ग्य इत्यत्र अकारस्य लोपः अकारस्य यस्येति च इति लोपः तर्हि किम् अवशिष्टं गार्ग्यु गार्ग्यु ईय इति अवशिष्टं गार्ग्यु ईय गार्ग्यु ईय इदानीं परिशिष्टस्य यञः यकारस्य लोपमाह इदानीं का स्थितिरस्ति गार्ग्यु ईय इति अस्ति इदानीं यकारस्य लोपः करणीयः तन्निमित्तम् इदानीम् अग्रिमं सूत्रम् एतावत्पर्यन्तं किं जातम् इत्युक्ते गर्गाणां छात्राः इत्यर्थे गार्ग्यशब्दात् छप्रत्ययः गार्ग्यशब्दात् छकारस्य इयादेशः गार्ग्य ईय इति स्थिते तत्र विद्यमानस्य अकारस्य यस्येति च इति लोपे गार्ग्यु ईय इति स्थितिरस्ति एतावत्पर्यन्तम् अवगतमस्ति वा कोऽपि क्लेशः नास्ति अवगतम् महोदय अत्र गर्गाः प्रथमं तु यै इति कृतं तद् गार्ग्यः इति आगतः पुनः अत्र कुत्र पुनः बहुवचने हाँ बहुवचन एकवचने न एकवचने द्विवचने न बहुवचने यञोश्च इति सूत्रेण लुक् भवति तत्कृते बहुत्वे इति उक्तं बहुवचने हाँ बहुवचने लुक् जातम् अतः इदानीं गर्गाः इति जातं गार्ग्यः गार्ग्यौ गर्गाः बहुवचने वदतु अतः गर्गाणां छात्रः प्रश्नः किमर्थम् आगतः छ प्रत्ययः गर्गाः प्रति करणीयं वा नो चेत् गर्गाणां छात्राः इति करणीयम् इदानीम् अग्रे छ प्रत्ययः करणीयः खलु तर्हि कस्मात् भवति यतो बहुवचने एकवचने चेत् गार्ग्य इत्यस्मादेव चिन्ता नास्ति बहुवचने चेदपि गार्ग्य इत्यस्मादेव बहुवचने चेत् लुक् भवति खलु यञः यञोश्च इति सूत्रेण लुक् भवति खलु तर्हि इदानीं किं स्वीकरणीयं गर्ग इत्यस्मात् छ इति दर्शनीयं वा गार्ग्य इत्यस्मात् छ इति दर्शनीयं वा इति प्रश्नः खलु बहुवचनात् नाम गर्गाणां छात्राः इति गर्गस्य गार्ग्यस्य छात्राः इति न गार्ग्ययोः छात्राः इति न गर्गाणां छात्राः इति बहुवचनविवक्षायां तत्र यञोश्च इति लुक् प्राप्यते सत्यं लुक् भवति चेत् पुनः गर्ग इत्येव भवति गर्ग इति भवति चेत् वृद्धसंज्ञा न भवति सत्यं वृद्धसंज्ञा नास्ति चेत् वृद्धाच्छः अपि न भवति अतः किमुक्तम् अत्र बहुत्वेपि यदि भवन्तः अग्रे छप्रत्ययम् इयादेशम् अजादिप्रत्ययं प्राप्स्यन्ति अग्रे तर्हि इदानीं भवन्तः यञः लोपं मा कुर्वन्तु नाम लुकं मा कुर्वन्तु इति एतत् सूत्रं वदति गोत्रप्रत्ययस्य अलुक् स्यात् अलुक् भवति चेत् गार्ग्य इत्येव तिष्ठति खलु गार्ग्य इति तिष्ठति चेत् वृद्धसंज्ञा भवति वृद्धसंज्ञा भवति वृद्धाच्छः भवति छप्रत्ययः भवति इयादेशो भवति इयादेशे गार्ग्य ईय इति भवति इदानीं यस्येति आकारलोपे गार्ग्य ईय इति स्थितिरस्ति एतद् भविष्यति काले अत एव विवक्षिते इति उक्तम् अजादौ प्राग्दीव्यतीये विवक्षिते अग्रे वयं करिष्यामः अवश्यं यदि वृद्धसंज्ञा भवति तर्हि अवश्यं वृद्धाच्छः इति गर्गाणां छात्र इत्यर्थे अवश्यं कुर्मः तर्हि छप्रत्ययं कुर्मश्चेत् ईयादेशो भवति अजादिः प्राप्यते अत्र छप्रत्ययः प्राग्दीव्यतीयः अस्ति अतः नाम छप्रत्ययः भविष्यति काले भविष्यति इति छप्रत्ययो भवति चेत् अवश्यम् ईयादेशः भवत्येव ईयादेशः भवति चेत् अजादिः अवश्यं प्राप्यते एवं रूपेण भविष्यति निश्चयं
नाम भविष्यति काले एतत् सर्वं करिष्यामः, अवश्यम् एतत् सर्वं भविष्यति इति इदानीमेव ज्ञात्वा एतत् सर्वं कार्यं कुर्मः, नाम गोत्रप्रत्ययस्य अलुक् कुर्मः। स्पष्टं महोदय। अवगतं वा? एवमस्ति। अतः यदि वृद्धसंज्ञा भवति, वृद्धाच्छः भवति, छप्रत्ययो भवति, इयादेशो भवति, इयादेशः भवति चेत् अजादिः प्राप्यते, अजादिः अस्ति चेत् गोत्रप्रत्ययस्य यः लुक् प्राप्तः, यजनोश्च इति सूत्रेण बहुत्वे यः लुक् प्राप्तः सः लुक् न भवति इति। लुक् न भवति चेत् गार्ग्य इत्येव तिष्ठति। अतः वृद्धाच्छः इति अवश्यं छप्रत्ययो भवति, छप्रत्ययः भवति, एवं परस्परं सम्बन्धः। अतः इदानीं गार्ग्यु ईय इति स्थिते इदानीं यकारलोपनिमित्तं सूत्रमस्ति। तस्मात् पूर्वं तत्र तत्त्वबोधिन्यां किमस्ति इति पश्यामः। गोत्रे लुगचि, तत्त्वबोधिन्यां गोत्रे लुगचि नाम गोत्रे अलुग् अचि इति। गोत्रे किं? गोत्रार्थकप्रत्ययस्यैव अलुग् यथा स्यात्। नाम गोत्रे इति किमर्थं? नाम गोत्रापत्यम् इत्यर्थे यः प्रत्ययः भवति तस्यैव अलुक् स्यात्। गोत्रार्थभिन्नप्रत्ययस्य लुक् भवितुमर्हति इति। गोत्रार्थे यः प्रत्ययः तस्यैव अलुक् इति तत्र गोत्रे इति उक्तम्। अत एव नेह कुवलस्य इदं कौवलं, कुवलस्य इदं कौवलं, बदरस्य इदं बादरम् इति कुवली बदरी शब्दौ हि गौरादि ङीषन्तौ षिद्गौरादिभ्यश्च इति गौरादिगणे कुवलशब्दः अस्ति, बदरशब्दः अस्ति, तस्मात् ङीष् भवति, अतः कुवली बदरी इति रूपं भवति। ताभ्यां कुवली बदरी शब्दाभ्यां फलरूपे विकारे नाम कुवल्याः फलं, बदर्याः फलम् इत्यर्थे अनुदात्तादेरञ् अनुदात्तादेश्च इति तत्र अन्यप्रत्यये किं भवति? कुवली अन्य इति, बदरी अन्य इति प्राप्तं। प्राप्ते तस्य नाम तस्य अन्यप्रत्ययस्य फले लुक् नाम तत्र कुवल्याः विकारः अथवा बदर्याः फलं, बदर्याः विकारः इत्यर्थे यः अनुदात्तादेश्च इति सूत्रेण अन्य प्राप्तः तस्य प्रत्ययस्य फले लुक्। यदि फलार्थे प्रत्ययः अस्ति तस्य लुक् भवति इति उक्तं। फलार्थे कः प्रत्ययः अस्ति? अत्र अन्यप्रत्ययः अस्ति, अनुदात्तादेश्च इति अन्यप्रत्ययो वर्तते। अन्यप्रत्ययः अस्ति चेत् तस्य फले लुक् इति सूत्रेण लुक् भवति। लुक् भवति चेत् किम् अवशिष्टं? फले लुक् प्रत्ययः कृतः, तर्हि ततः इदम् इत्यर्थे अजादिप्राग्दीव्यतीये विवक्षिते अनेन अलुक् न भवति इति वृद्धत्वाभावात् छः न इति भावः। न ततः इदम् इत्यर्थे इदानीं फले लुक् इति अन्यप्रत्ययस्य लुक् कृतः। लुक् भवति चेत् किं जातं? कुवल बदर इत्येव जातं। तथा भवति चेत् ततः इदं नाम कुवलात् इदं बदरात् इदम् इत्यर्थे अजादिप्राग्दीव्यतीये विवक्षिते नाम तस्येदं ततः ततः इदं तस्येदम् इत्यर्थे नाम बदरस्य इदं कुवलस्य इदम् इत्यर्थे इदानीं इदमर्थे नाम तस्येदमिति सूत्रेण कुवलस्य इदं बदरस्य इदम् इत्यर्थे अजादिप्राग्दीव्यतीये विवक्षिते नाम अण् प्रत्यये विवक्षिते अनेन अलुक् न भवति। किमर्थम् इत्युक्ते अत्र कुवलस्य इदम् इदमर्थे खलु तत्र प्रत्ययः अण् प्रत्ययः अजादिप्रत्ययः अस्ति, अजादिप्रत्यये विवक्षिते इति अजादिप्रत्ययः वर्तते, परन्तु अत्र फले लुक् इति लुक् जातः।
पुनः कुवलस्य इदम् इत्यर्थे अत्र वृद्धसंज्ञापि नास्ति। वृद्धसंज्ञा वृद्धत्वाभावात् छप्रत्ययोऽपि न भवति। अतः छप्रत्ययः भवति, ईयादेशः भवति, ईयादेशः भवति, याजादिप्रत्ययः भवति। एवं रूपेण भविष्यति प्रत्ययं मनसि निधाय इदानीं तत्र अलुक् कर्तुं न शक्नुमः। किमर्थमिति चेत् अत्र वृद्धसंज्ञा एव नास्ति। वृद्धसंज्ञायाः अभावात् वृद्ध वृद्धाच्छः अपि वक्तुं न शक्यते इति। अतः इदमर्थे तस्येदं नाम कुवलस्य इदम् इत्यर्थे अजादिप्रत्ययः नाम तस्येदमिति सूत्रेण अण्प्रत्यये विवक्षिते, अजादिप्रत्यये प्राग्दीव्यतीये विवक्षितेऽपि अनेन सूत्रेण अलुक् न भवति। किमर्थम् अलुक् न भवति इति चेत् अत्र वृद्धत्वाभावात्, यतोहि कुवल इति अस्ति, बदर इति अस्ति, वृद्धसंज्ञाभावात् अत्र छप्रत्ययः न भवति इत्यर्थः। अतः विवक्षिते इति अत्र गोत्रप्रत्ययार्थः नास्ति इति कारणेन अत्र प्रवृत्तिरेव नास्ति। गोत्रप्रत्ययस्य अलुक् इति खलु, गोत्रे किम् इत्येव पृष्टम्। अत एव नेह इति उक्तं। गोत्रप्रत्ययः नास्ति, अतः अत्र अलुक् अपि नास्ति। नाम लुक् भवति केन सूत्रेण, फले लुक् इति सूत्रेण। अतः लुक् भवति चेत् अत्र वृद्धसंज्ञा नास्ति, वृद्धत्वाभावात् छप्रत्ययोऽपि न भवति। अतः कुवलस्य इदम् इत्यर्थे तत्र अलुक् नास्ति, लुगेव भवति इति तात्पर्यम्। अग्रे विवक्षित इति, विवक्षित इति अजादि अचि विवक्षिते इति खलु। अचीति विषयसप्तमी, परसप्तमीत्वे तु अवृद्धत्वात् छस्य अप्राप्तौ अणैव स्यात् इति भावः। इदानीं गर्गाणां छात्राः इति उक्तं। यदि परसप्तमीत्वं स्वीकुर्मः तर्हि गर्ग इति अस्ति। इदानीं गर्ग इति अस्ति चेत् वृद्धसंज्ञा नास्ति, वृद्धसंज्ञा नास्ति चेत् छप्रत्ययोऽपि न भवति। छप्रत्ययः न भवति चेत् कः तर्हि, तर्हि तस्येदमिति तत्र अण् प्रत्ययः एव स्यात्। नाम गर्गाणां छात्रा इत्यर्थे अण् प्रत्ययः स्यात्। अण् प्रत्ययः भवति चेत् पुनः गार्ग्यः एवं रूपं न भवति इति तत्र विषयसप्तमी स्वीक्रियते। विषयसप्तमी चेत् अग्रे कार्यं भविष्यति चेदपि चिन्ता नास्ति, इदानीमेव वयं कार्यं कर्तुं शक्नुमः इति तस्य आशयः। अनन्तरं गर्गाणामिति, गर्गाणां छात्राः, गर्गाणामिति कथं निष्पन्नम् इति चेत् आपत्य बहुत्वविवक्षायां यजनोश्च इति लुक्। आपत्य बहुत्वविवक्षायां नाम गर्गस्य गोत्रापत्यानि पुमावसः इति आपत्य बहुत्वविवक्षायां यजनोश्च इति सूत्रेण लुक् भवति। यजनोश्च इति सूत्रेण लुक् भवति। अत एव तत्र गर्ग इत्येव जातं। गार्ग्य इत्यस्मात् जस् प्रत्ययः कृतः बहुत्वे। इदानीं यजनोश्च इति सूत्रेण यन् प्रत्ययस्यैव लुक्। यन् प्रत्ययस्यैव लुक् चेत् मूलशब्दः एव आगतः, गर्ग जस्, तर्हि रामाः इति वत् गर्गाः इति जातम्। स च अजादिप्रत्यये चिकीर्षिते अनेन प्रतिषिद्धः, स च लुक्। यजनोश्च इति सूत्रेण यः लुक् सः अजादिप्रत्यये चिकीर्षिते। अजादिप्रत्यये इत्युक्ते गर्गाणां छात्राः इत्यर्थे यः वृद्धाच्छः इति छप्रत्ययः कर्तुम् इष्यते, तादृशे अजादिप्रत्यये, छप्रत्यये ईयादेशो भवति। अतः अजादिप्रत्यये चिकीर्षिते अनेन प्रतिषिद्धः, अनेन गोत्रे लुगचि इति सूत्रेण सः लुक् प्रतिषिद्धः, लुक् न भवति। तर्हि अलुक् एव भवति चेत् गार्ग्य इति तिष्ठति। गार्ग्य इति तिष्ठति चेत् गार्ग्य शब्दात् छे कृते, गार्ग्य इति अस्ति चेत् वृद्धसंज्ञा अस्ति, वृद्धसंज्ञा अस्ति चेत् छप्रत्ययो भवति। छे कृते तस्य छकारस्य ई आदेशः, ई आदेशे गार्ग्य ईय इति जातं। यस्येति च इति अकारलोपे गार्ग्य ईय इति जातं। बालमनोरमायामपि एतावदेव जातमस्ति।
तत्रापि एवमेव अस्ति। इदानीं गार्ग्य ईय इत्यवस्थायां सूत्रमुच्यते आपत्यस्य च तद्धितेनाति। आपत्यस्य च तद्धितेनाति इति सूत्रम्। आपत्यस्य च तद्धिते अनाति इति पदच्छेदः। हलः परस्य आपत्ययकारस्य लोपः स्यात् तद्धिते परे, न तु आकारे अनाति। न आत् अनात् तस्मिन् अनाति इति। अनाति नाम आकारभिन्ने, आकारः न भवेत् इति। इदानीं गार्ग्य ईय इति स्थितिः। अनाति इति छेदः ढे लोपे कद्वराः इत्यतः लोपः इत्यनुवर्तते। ढे लोपः इति सूत्रात् लोपः इति अनुवर्तते। सूर्यतिष्यागस्त्यम् इति इत्यादि सूत्रेण तत्र यः इति षष्ठ्यन्तम् अनुवर्तते, नाम यकारस्य इत्यर्थः। यकारस्य इति सिद्धम्। हलस्तद्धितः इति हलस्तद्धितस्य इति सूत्रात् हलः इत्यपि पञ्चम्यन्तम् अनुवर्तते। तदाह हलः परस्य अपत्ययकारस्य इत्यर्थः। आपत्यस्य इत्युक्ते अपत्यसम्बद्धस्य यकारस्य, नाम अपत्यस्य इदम् आपत्यम् इति। अतः आपत्यस्य इत्यस्य कः अर्थः? अपत्यस्य इति स्यात् खलु इति चेत् आपत्यस्य नाम अपत्यस्य इदम् आपत्यम्। आपत्यं किम् इत्युक्ते आपत्यः यकारः, अपत्यसम्बद्धः यकारः इति। अतः वृत्तौ किं लिखितम्? अपत्ययकारस्य इति लिखितम्। नाम आपत्यस्य यकारस्य, अपत्यसम्बद्धस्य यकारस्य लोपः स्यात् तद्धिते परे इति। तद्धिते अत एव बालमनोरमायां हलः परस्य अपत्ययकारस्य अपत्यार्थकयकारस्य इत्यर्थः। यञः लुकि, यञः लुकि तु आदिवृद्धिः न स्यादिति भावः। इदानीं यञः लुक् भवति चेत् तत्र आदिवृद्धिः न भवति। नाम यकारस्य लुक् भवति चेत् तत्र नलमताङ्गस्य इति अस्ति, प्रत्ययलोपि प्रत्ययलक्षणं न भवति, अतः आदिवृद्धिरपि न भवति। अतः किं जातम्? इदानीं गार्ग्य ईय इति वर्तते। ईय, गार्ग्य ईय। अत्र गार्ग्य इत्यत्र गकारः हल् वर्तते। हलः परस्य अपत्ययकारस्य, नाम गोत्रापत्ये यः यकारः अस्ति, तस्य लोपः भवति कदा? तद्धिते परे। तद्धितः अस्ति तत्र ईयादेशः। यकारे परे नाम तद्धिते परे इत्युक्ते ईयादेशे, ईकारे परे, न तु आकारे इत्युक्ते आकारस्तु नास्ति अत्र। अतः इदानीं यकारलोपे किं जातं? गार्ग्, गार्ग् ईय, गार्गीय। बहुवचने गार्गीयाः इति भवति। गर्गाणां छात्राः गार्गीयाः इति रूपम्। एतावत्पर्यन्तं तत्र गर्गाणां छात्राः इत्यर्थे गार्ग्यशब्दात् छ प्रत्ययो भवति। ईयादेशे गार्ग्य ईय, अकारस्य यस्य इति चेति लोपे गार्ग्य ईय, आपत्यस्य च तद्धेनादि सूत्रेण यकारस्य लोपे गार्ग ईय, गार्गीय ऋत्वे विसर्गे गार्गीयाः इति रूपं भवति। एवं प्रक्रिया अस्ति। इदानीं बालमनोरमायाम् अग्रे विचारः अस्ति। एतावत्पर्यन्तम् अवगतं? कोऽपि सन्देहः अस्ति रूपविषये? स्पष्टं महोदय। स्पष्टमस्ति? उदाहरणं स्पष्टम्? आम्। अनन्तरं प्राग्दीव्ये, प्राग्दीव्यतीये किं गर्गेभ्यः हितं गार्गीयम् इति मूलं। तत्र तस्मात् पूर्वं बालमनोरमायां पश्यन्तु, एका पङ्क्तिरस्ति।
अल्लोपस्य आभीयत्वेपि न असिद्धत्वम् आरम्भसामर्थ्यात् इति पङ्क्तिरस्ति। इदानीं गार्ग्य ईय इति जातमस्ति। अत्र अकारस्य लोपः केन सूत्रेण? यस्येति च इति सूत्रेण अकारस्य लोपः जातः। इदानीं कस्य लोपं कर्तुम् इच्छामः? यकारस्य लोपं कर्तुम् इच्छामः। अतः इदानीं असिद्धवदत्राभाद् इति सूत्रमस्ति खलु। समानाश्रये तस्मिन् कर्तव्ये तदसिद्धं स्यात् इति वर्तते। समानाश्रये तस्मिन् कर्तव्ये तदसिद्धं स्यात् नाम किं समानाश्रयम्? यस्येति च इत्यपि समानाश्रयम्, पुनः आपत्यस्य च तद्धितेनादि इत्यपि समानाश्रयम्। तर्हि अल्लोपस्य नाम यस्येति च इति सूत्रेण अकारलोपस्य असिद्धवदत्राभादि सूत्रेण यदि असिद्धत्वं स्यात्, अल्लोपस्य असिद्धत्वम् इत्युक्ते अल्लोपः न भवति इत्यर्थः। अल्लोपः न भवति चेत् पुनः अकारः तिष्ठति खलु। अकारः भवति चेत् पुनः यकारस्य लोपः एव न स्यात् इति चेत् एवं वदामश्चेत् सर्वत्रापि एवमेव स्थितिर्भवति। यदि वयम् असिद्धवदत्राभाद् इति सूत्रेण आभीयासिद्धत्वं वदामः तर्हि अस्य सूत्रस्य कुत्रापि प्रवृत्तिरेव न भवति। यतोहि यत्र यत्र आपत्यस्य च तद्धितेनादि सूत्रं प्रवर्तते तत्र सर्वत्रापि अभियासिद्धत्वात् अकारलोपः असिद्धो भवति। अकारलोपः सिद्धः भवति चेत् तत्र अकारः तिष्ठति। अकारः तिष्ठति चेत् पुनः आपत्यस्य तद्धितेनादि सूत्रेण हलः परस्य तद्धितयकारस्य नाम अपत्ययकारस्य लोपः स्यात् तद्धिते परे इति साक्षात् नास्ति एव मध्ये अकारेण व्यवधानात्। अतः किमुक्तम्? आपत्यस्य तद्धितेनादि इति सूत्रारम्भसामर्थ्यात् अत्र आभीयासिद्धत्वं नास्ति। आभीयासिद्धत्वेपि असिद्धत्वम्, आभीयत्वेपि असिद्धत्वं नास्ति। नाम अत्र आपत्यस्य च तद्धितेनाति यस्येति च इति द्वयोः आभीयत्वेपि नाम अल्लोपस्य आभीयत्वेपि अत्र असिद्धत्वं नास्ति। आपत्यस्य च इति सूत्रस्य असिद्धत्वं नास्ति। असिद्धत्वमस्ति चेत् पुनः अत्र यकारलोपः न स्यात्। यकारलोपः न भवति चेत् गार्गीयाः इति रूपं न भवति। अतः आरम्भसामर्थ्यात् अत्र अल्लोपस्य आभीयत्वेपि न असिद्धत्वम् नाम अल्लोपः सिद्धः एव। अल्लोपः सिद्धश्चेत् आपत्यस्य चेत् सूत्रं प्रवर्तते इति तात्पर्यम्। किं प्रष्टव्यम्? Sir, may I have one very important doubt. May I ask one doubt, sir? Definitely. Yeah, yes, sir. My understanding is in the Asiddhavat Atrabar, if at a point in Prakriya Dasayam, at a step, if two sutras are equally applicable, then Asiddhatvam comes. Yes, definitely. But if one sutra makes changes and because of that another sutra is becoming applicable, there is no Asiddhatvam there. Here, Yasya teacher is only talking about akara, antya akarasya, angasya, antya akarasya, lukasyat. Astu. Apatyasya cha ityatra upadayakarasya lukasyat. Idanim upadha nasti. Idanim. So both of them cannot, they are not applicable at the same time. So there is no question of trying to justify aviyatve abhi asiddhatvam na syat iti. I mean, is there any need? Because at the time of Prakriya, both of them are not applicable. Yasyati cha is applicable, therefore you apply it. After applying, naturally the yakara thing is getting applied.
Can we say like that? समीचीनं समीचीनं नाम एकस्मिन्नेव समये At the same time, there is one Ah. point which you may not be directly involved. I have got Chaukamba, Prakhladagiri, Vedanta Kesari book. Yeah, yeah. In which the 149 Sutram, Surya, Dishya, Agastya, Matsyanam, Ya Upadaya. Upadhaya. It Upadayaha is written, Akaraha, which is correct. Yakaraha bhavati marati va Akaraha. तत्र यकारः अस्ति तत् Surya, Tishya, Agastya, Matsyanam, Ya Upadayaha. Iti correct. या उपधाया. So Yaha is directly Anuvritti here. Yes, yes. Because Yaha. my book says A Upadayaha. Cha No. Upadayaha. Sorry. No, या उपधाया. The cha should be cut. Thank you. या इत्युक्ते यकारस्य षष्ठी. यकारस्य उपधायाः यकारस्य इति तत्र. Thank you. Thank you. या इति षष्ठ्यन्तम् अनुवर्तते इति. तदेव मूले अत्रैव नाम बालमनोरमायां लिखितं सूर्यतिष्य इति सूत्रेण मत्स्यानां य उपधाय य उपधाय नाम य इति प्रथमान्तं न षष्ठ्यन्तं नाम यकारस्य उपधायाः यकारस्य इत्युक्ते उपधाभूतस्य यकारस्य इति तात्पर्यम् हलस्तद्धितस्य इति सूत्रेऽपि तदेव लिखितं हलः परस्य तद्धितयकारस्य उपधाभूतस्य लोपः स्यात् तत्र ईकारे परे इति ईकारे तद्धिते च इति तत्र उक्तम् अतः उपधायाः यकारस्य इति तत्र य इति अत्र भवतां प्रश्नः उत्तमः समीचीनः नाम Then now come to think of it. If at the Prakriya Dasa both are applicable, here also both are applicable. Yes. Yasya is also applicable. Upada Yakarasya Lopaha also applicable. Therefore, Asiddham, that's why Upada is getting this thing. If you take the Upada as an Anuvritti, Yasya Lopaha means that is different. Yasya Upadayaha Lopaha. Will you take the Anuvritti of Upadaya also? Yes, Or you yes. should not? That's Correct. what I... Yes. समीचीनम् उत्तमम् तर्हि इदानीम् आपत्तिस्य च तद्धितेनाति इति सूत्रस्य का अपेक्षा यतोहि हलस्तद्धितस्य इति सूत्रेणैव अत्र यकारस्य लोपः वक्तुं शक्यते इति प्रश्ने तत्र उक्तं हलस्तद्धितस्य इति यलोपस्य अत्र प्रसक्तावपि न्याय्यत्वात् इदमेव भवति इति लिखितम् न्यायत्वात् एतत् सूत्रमेव अत्र करणीयम् तत्र हलस्तद्धितस्य इत्यस्य हलः परस्य तद्धितयकारस्य उपधाभूतस्य लोपः स्यात् ईकारे तद्धिते च परे अत्रापि एवमेव अस्ति गार्ग्य ईय इत्यवस्थायाम् इदानीं यः यकारः अस्ति सः उपधाभूतः इत्युक्ते इदानीम् उपधायां नास्ति उपधाभूतः उपधायाम् आसीत् पूर्वम् अतः तत्र हलस्तद्धितस्य इति सूत्रेणैव अत्र लोपः वक्तुं शक्यते खलु इति चेत् एवम् अत्र प्रसक्तावपि तत्र अनेनैव न्यायत्वात् नाम विशिष्य अत्र अपत्ययकारः इति उक्तं तत्र किम् उक्तमस्ति हलः परस्य तद्धितयकारस्य इति उक्तमासीत् अतः तत्तु सामान्यं भवति एतत्तु विशिष्य अपत्यार्थे एव उक्तत्वात् अतः प्रकृतोदाहरणे हलस्तद्धितस्य इत्यपेक्षया आपत्यतद्धितेनाति इति विशेषविहितत्वात् नाम आकारे परे न भवति इत्यादि नियमाः अत्र वर्तन्ते इति कारणात् अनेन सूत्रेणैव यकारलोपः कर्तव्यः इति तस्य आशयः अतः हलस्तद्धितस्य इति यलोपस्य अत्र प्रसक्तावपि नाम गार्गीयाः इति उदाहरणे प्रसक्तावपि न्यायत्वात् इदमेव युक्तं न्यायत्वं नाम एतदेव
नाम विशेषविहितत्वात् एतदेव करणीयम्। नो चेत् तद्धितस्य हलस्तद्धितस्य इति सूत्रेणापि रूपं तु साधयितुं शक्यते इति तस्य तात्पर्यम्। अनन्तरं तत्त्वबोधिन्याम् आपत्यस्य इति ढे लोपो कद्रुवाः इत्यतः लोपः इत्यनुवर्तते। सूर्यतिश्य इत्यतः यः इति, हलस्तद्धितस्य इत्यतः हलः इति, तदाह हलः परस्य इति। आभीयत्वेपि अल्लोपः न असिद्धः आरम्भसामर्थ्यात्। वस्तुतः यलोपे स्थानिवद्भावः अपि प्राप्यते। स्थानिवद्भावस्य यलोपे निषेधः अपि उक्तः, अतः तत्र स्थानिवद्भावः न दर्शितः। नो चेत् अचः परस्मिन् पूर्वविधौ इति प्रवर्तते। पुनः नपदान्तस्य नपदान्तद्विर्वचनवरे यलोप इति यकारलोपे कर्तव्ये स्थानिवद्भावः न भवति इति उक्तम्। अतः अत्र स्थानिवद्भावः न दर्शितः, अपि तु आभीयासिद्धत्वं दर्शितम्। यद्यपि आभीयासिद्धत्वं तत्र समानाश्रये भवति। समानाश्रयं कदा भवति इत्युक्ते यथा महोदयेन इदानीम् उक्तम्, उभयोः स्थितौ वस्तुतः भवति, परन्तु इदानीम् एकस्य लोपः भवत्येव। तो यकारस्य लोपस्तावत् अकारलोपानन्तरम् उक्तः। यदि उपधायाः यकारः इति उच्येत तर्हि समाने समये प्रवृत्तिः। परन्तु अत्र उपधायाः इति अत एव उच्यते, अत एव उपधायाः इति नानुवर्तितमिति तदेव अग्रे उच्यते। नाम सूत्रारम्भसामर्थ्यादेव तत्र असिद्धत्वं न वक्तव्यमिति। नो चेत् तत्र उपधायाः इति अनुवृत्तौ प्रसक्तिरेव नास्ति। नाम स्वतः एव तत्र दोषनिवारणं भवति। अत एव उपधायाः इति नानुवर्तितम्। नाम तत्र य उपधायाः, मत्स्यानां य उपधायाः, उपधायाः इति न स्वीकृतं, केवलं यः इत्येव स्वीकृतं। यकारस्य लोपः भवति। हलस्तद्धितस्य इत्यत्र तु उपधायाः इति अस्ति, उपधाभूतस्य यकारस्य इति वर्तते, परन्तु अस्मिन् सूत्रे नास्ति इति। न तु सूत्रारम्भसामर्थ्यादेव तत्र असिद्धत्वप्रवृत्तिः नास्ति इति। तदेव व्याचष्टे यकारस्य इति, नाम अपत्ययकारस्य इति उक्तम्। अपत्ययकारस्य उपधाभूतस्य इति नोक्तम् इति तात्पर्यम्। एतावत्पर्यन्तं गार्गीयाः इति सिद्धमस्ति। अनन्तरं दलप्रयोजनम् आरभ्यते। प्राग्दीव्यतीये किम्, अजादौ प्राग्दीव्यतीये विवक्षिते इति उक्तं खलु इति चेत् गर्गेभ्यः हितं गर्गीयम् इति भवति। गर्गेभ्यः हितं, गर्गेभ्यः हितम् इति बहुवचनान्तात् तत्र हितार्थे वृद्धाच्छः इति छप्रत्ययो भवति। तस्मै हितम् इत्यर्थे गार्ग्यशब्दात् छप्रत्ययो भवति। तस्य तस्मै हितम् इति गार्ग्यशब्दात् यः छप्रत्ययो भवति, तस्य प्राग्दीव्यतीयत्वाभावात् तस्मिन् परे यञ्जनोश्च इति यञः लुग् भवत्येव। तस्मै हितम् इत्यर्थे यः छप्रत्ययः क्रियते, सः छप्रत्ययः नाम तस्मै हितम् इत्यर्थे यः छप्रत्ययः तत्र उच्यते, सः प्राग्दीव्यतीयः नास्ति। तस्मात् अजादिप्रत्ययः अस्ति चेदपि, नाम छप्रत्ययादेशो भवति, अजादिप्रत्ययः अस्ति चेदपि तत्र यजनोश्च इति अवश्यं लुक् भवत्येव। यतोहि अस्य प्रत्ययस्य प्राग्दीयत्वं नास्ति, प्राग्दीव्यतीयत्वं नास्ति। अतः गोत्रे लुगचि इति सूत्रेण अलुक् न भवति, अपि तु यजनोश्च इति सूत्रेण लुगेव भवति। अतः तत्र गर्ग इत्येव जातम्। अतः गर्ग पुनः गार्ग्यशब्दात् छप्रत्ययः कृतः। ईयादेशे यञ्जनोश्च इति लुकि पूर्वदेव गर्ग ईय
अकारलोपे गर्गीय इति, अतः गर्गीयम् इति सिद्धम्। अतः इदानीं तत्र प्राग्दीव्यक्तीयत्वाभावात् तस्मिन् परे इत्युक्ते छप्रत्यये परे यनयोश्च इति यनः लुक् भवत्येव। लुक् भवति चेत् तत्र गर्ग इत्येव जातं। गर्ग छ गर्ग ईय यस्य अकारलोपे गर्गीयम् इति सिद्धम् इति बालमनोरमायां तत्त्वबोधिन्यां तस्मात् पूर्वं किञ्चिदस्ति। तत्त्वबोधिन्याम् आपत्यस्य इति किम्? आपत्यस्य इति किमर्थम् उक्तम्? साङ्काश्यकः, काम्पिल्यकः, साङ्काश्यकः सङ्काशेन निर्वृत्तम्, कम्पिलेन निर्वृत्तम् इति सङ्काशादिभ्योऽन्यः इति ण्यप्रत्यये साङ्काश्य काम्पिल्य इति रूपं सिद्धम्। तस्मात् धन्वयोपधात् इत्यादिना वुञ् प्रत्यये अकादेशे साङ्काश्यक काम्पिल्यक इति एवं रूपं सिद्ध्यति। अत्र यः ण्यप्रत्ययः यः यप्रत्ययः अस्ति सः अपत्ययकारः नास्ति। अयं यः यप्रत्ययः निर्वृत्तार्थे तेन निर्वृत्तम् इत्यर्थे सङ्काशादिभ्योऽन्यः इति ण्यप्रत्ययः जातः। अतः अत्र यः ण्यप्रत्ययो दृश्यते सः अपत्यसम्बद्धयकारः नास्ति तत्र। अतः अनेन सूत्रेण अत्र अलुक् न भवति, अपि तु आपत्यस्य इति किं खलु तथैव तिष्ठति रूपं। नाम यजनोश्च इति सूत्रेण तु लुक् नास्ति, यञ् नास्ति, अतः अत्र लुगेव नास्ति। साङ्काश्यकः काम्पिल्यकः इत्येव। यञ् अस्ति चेदेव यजनोश्च इति लुक् प्रवर्तते। अतः अत्र यकारः अस्ति इति कारणेन लोपः नास्ति। नो चेत् आपत्यस्य इति निष्कासयामश्चेत् हलः परस्य यकारस्य लोपः स्यात् तद्धिते परे इति सूत्रार्थः भवेत्। तदा अत्र साङ्काश्य इति यः यकारः अस्ति सः शकारात् हलः परः अस्ति। तर्हि अग्रे तु अजादिप्रत्ययः अस्ति, नाम तद्धितप्रत्ययः अस्ति, आकारस्तु नास्ति। अतः आपत्यस्य च तद्धितेनाति सूत्रेण आपत्यस्य च इति नास्ति चेत् निर्वृत्तार्थे विद्यमानस्य यकारस्यापि लोपः स्यात्। तर्हि साङ्काश्यकः इति रूपमेव न स्यात्। अतः किम् उक्तम्? आपत्यस्य च इति उक्तं, नाम अपत्यसम्बद्धयकारः एव भवेत्। अत्र तु निर्वृत्तसम्बद्धयकार, निर्वृत्तार्थे विद्यमानः यकारः। अतः अत्र साङ्काश्यकः काम्पिल्यकः इत्यादिषु तत्र यकारलोपो न भवति इति तात्पर्यम्। पुनः तद्धिते इति किं? गार्ग्यौ गार्ग्ययोः गार्ग्य औ इति अस्ति। इदानीं तद्धिते इति न वदामश्चेत् गार्ग्य इत्यत्र गार्ग हल् हल् वर्तते, अग्रे अपत्य यकारोपि वर्तते गर्गादिभ्यो यञ्। पुनः अग्रे तत्र प्रत्ययः अपि अस्ति, औ इति प्रत्ययः। अतः औ इति प्रत्यये अत्र आकारस्तु नास्ति। अतः औ इति प्रत्यये अत्र यकारस्य लोपः स्यात्। यकारलोपः भवति चेत् पुनः अनिष्टं रूपं स्यात्। अतः तद्धिते इति उक्तम्। अत्र औ प्रत्ययस्तावत् तद्धितः नास्ति, सुप्रत्ययः। एवमेव गार्ग्ययोः इत्यत्रापि ओस् प्रत्ययः। अतः अनयोः परयोः अत्र यकारस्य लोपः नास्ति इति तात्पर्यम्। अनाति इति किम्? आकारे परे लोपः न भवति। आकारः नास्ति चेदेव यकारलोपः। गार्ग्यायणः इत्यत्र गार्ग्य आयन, तत्र यञ्योश्च इति फक् प्रत्यये, यञन्तात् फक् प्रत्यये गार्ग्यायणः कात्यायनः रूपेण रूपाणि भवन्ति। गार्ग्य आयन नाम फक् प्रत्यये फकारस्य आयनेन इति आयनादेशे
गार्ग्य आयन इति अस्ति। अत्र गार्ग्य इत्यत्र हलः परः आपत्ययकारः अस्ति, अग्रे तद्धितप्रत्ययोऽपि वर्तते, अतः अत्र यकारस्य लोपः स्यात्। यस्य आकारलोपे यकारलोपः स्यात्। परन्तु अनाति इति उक्तम्, आकारः अग्रे न भवेत् इति उक्तम्। अत्र तु आकारः अस्ति, अतः अनेन सूत्रेण यकारस्य लोपो नास्ति, अपि तु यस्येति चेति लोपस्तु भवति। अतः गार्ग्य आयन गार्ग्यायन णत्वे गार्ग्यायणः इति रूपं भवति इति तत्र तत्त्वबोधिन्यां विचारः। एवमेव गर्गीयमिति तस्मै हितम् इति तत्र छप्रत्यये गर्गीयमिति रूपं भवति। अतः लुक् भवति चेत् पुनः आदिवृद्धिर्नास्ति। अतः मूले तदेव लिखितं, यनः लुक् भवत्येवेति नादिवृद्धिरिति भावः इति बालमनोरमायाम्। अतः गर्गीयमित्येव तत्र तत्त्वबोधिन्यां गार्गीयमिति लिखितं, गर्गीयमिति भवेत्, गर्गीयमित्येव। अनन्तरम् अचि किं गर्गेभ्यः प्रष्टव्यम्। महोदय, वुञि प्रत्ययः केन सूत्रेण? हा? वुञि प्रत्ययः केन सूत्रेण? साङ्काशादि। हा, संका तत्र तु संकाशादिभ्यः ण्यः ण्यप्रत्ययः, धन्वयोपधाति तत्र वुञ् प्रत्ययः। अत्र अण् भवति वा? योपधात् तेन अत्र तेन निवृत्तम् इति उक्तं किल, तत्र अण् भवति वा? न, संकाशादिभ्यो ण्यः, संकाशेन निर्वृत्तं साङ्काश्यमिति संकाशादिभ्यो ण्यः इति ण्यप्रत्ययः। वुञि तर्हि काम्पाल् इत्यत्र वा? वुञि किन्तु कुत्र भवति? वुञि तदेव साङ्काश्य इति शब्दात् वुञ् प्रत्ययः, यकारोपध शब्दात् धन्वयोपधात् इति अस्ति खलु। यकारोपधात् शब्दात् तत्र वुञ् प्रत्ययः। अस्तु, आमाम्। नाम संकाशेन निर्वृत्तं नगरं साङ्काश्यम्। संकाशः इति कश्चित् राजा, तेन निर्वृत्तं तेन निर्मितं नगरं साङ्काश्यम् इति जातं। साङ्काश्ये भवम् इत्यर्थे धन्वयोपधादिसूत्रेण पुनः वुञ् प्रत्ययः। अतः साङ्काश्य युवोरनाकौ इति अकादेशे यस्येति आकारलोपे साङ्काश्यक एवमेव काम्पिल्यक इति रूपं जातम्। एवं महोदय। ओके, अवगतं? कोऽपि प्रश्नः? इदानीम् अग्रिममस्ति दलप्रयोजनम्। अचि किं गर्गेभ्यः आगतं गर्ग्यरूपम् इति। अचि किं गर्गेभ्यः आगतं गर्ग्यरूपम्, गर्ग्यरूप्यं गर्गरूप्यं हेतुमनुष्येभ्योऽन्यतरस्यां रूप्यः इति ततः आगतम् इत्यर्थे हेतुवाचकेभ्यः मनुष्यवाचकेभ्यश्च तत्र विकल्पेन रूप्यप्रत्ययो भवति आगतम् इत्यर्थे। इदानीं गर्गेभ्यः आगतम् इत्यर्थे रूप्यप्रत्ययः करणीयः। इदानीं बालमनोरमां पश्यन्तु। हेतुमनुष्येभ्योऽन्यतरस्यां रूप्यः इति रूप्यप्रत्ययः, तस्य रूप्यप्रत्ययस्य प्राग्दीव्यतीयत्वेपि अयं रूप्यप्रत्ययः प्राग्दीव्यतीयः अस्ति, तद्धितः अस्ति, परन्तु अजादित्वाभावात् तस्मिन् परे यञः अलुक् न, नाम गोत्रे लुगचि सूत्रेण अलुक् न लुगेव भवति। नाम गोत्रप्रत्ययस्य तत्र यञः लुक् भवति इति। लुक् भवति चेत् किं जातं? तत्र गर्गेभ्यः खलु बहुवचने, अतः लोपे लुकि गर्गरूप्यम् इति जातम्।
यदि तु अजादौ प्राग्दिव्यतीये प्रत्यये परे इति व्याख्यायेत, विवक्षिते इति न, चिकीर्षिते इति न, परे इति व्याख्यायेत, तर्हि गार्ग्यशब्दात् छे तस्य ईयादेशे कृते अलुग्विधिः प्रवर्तेत, न तु ततः प्राक्। नाम यदि अजादौ प्राग्दिव्यतीये प्रत्यये परे इति वदामः, तर्हि गार्ग्यशब्दात् छप्रत्यये, नाम गार्ग्य इति शब्दः अस्ति, तस्मात् छप्रत्यये तस्य ईयादेशे कृते अलुग्विधिः प्रवर्तेते, नाम विवक्षिते इति न, तदनन्तरमेव यदा गार्ग्यशब्दात् छप्रत्ययः प्रवर्तते तदा ईयादेशो भवति, तदा एव इदानीं यकारस्य लोपः प्रवर्तेत, न तु ततः प्राक्। पूर्वं तत्र यकारलोपः न प्रवर्तते। तर्हि एवञ्च छप्रवृत्तेः प्राक्, नाम इदानीं विवक्षिते इति वदामः खलु, छप्रवृत्तेः प्राक् नाम चकारादेशात् पूर्वं यञञोश्च इति यञः लुकि कृते, इदानीं छप्रत्ययात् पूर्वं गर्गे तत्र गर्गेभ्यः हितं खलु, बहुत्वमस्ति इति कारणेन यञञोश्च इति लुक् भवति। यञञोश्च इति लुक् भवति चेत् गर्ग इत्येव जातं। गर्ग इति भवति चेत् वृद्धत्वं नास्ति, वृद्धत्वं नास्ति चेत् वृद्धाच्छः न भवति, छप्रत्ययो न भवति चेत् अभीष्टं न सिद्ध्यति इति। अतः किमुक्तं तत्र, तदा किं भवति, अणि हा तत्र उच्यते एवञ्च छप्रवृत्तेः प्राक् यजनोश्च इति यञः लुकि कृते आदिवृद्धेः निवृत्तौ गर्गशब्दस्य वृद्धत्वाभावात् ततः वृद्धाच्छः इति छप्रत्ययः न स्यात्। छप्रत्ययो न भवति, कः प्रत्ययो भवति चेत् अणि कृते, अणि सति अण् प्रत्ययो भवति, तस्येदमिति अण् प्रत्ययः भवति। अण् प्रत्यये गर्गाश्छात्राः इत्येव स्यात्, गर्गाः छात्राः इत्येव स्यात्, न तु गार्गीयाः। वस्तुतः गार्गीयाः इति इष्टं, गार्गीयाः इति न भवेत्, गर्गाः छात्राः इत्येव स्यात् इति। अतः अजादौ प्रत्यये विवक्षिते इति व्याख्याने तु छप्रत्यये विवक्षिते इत्यर्थः। अतः तत्प्रवृत्तेः प्रागेव, छप्रत्ययप्रवृत्तेः प्रागेव यञि सति तत्र यञः अलुक् भवति, यतोहि तत्र गोत्रे लुगचि इति प्रवर्तते, अलुक् भवति, अलुक् प्रवृत्तौ यञन्तस्य वृद्धत्वात्। अलुक् भवति चेत् यञः लुक् नास्ति खलु, यञः लुक् नास्ति चेत् गार्ग्य इत्येव तिष्ठति, गार्ग्य इति अस्ति चेत् वृद्धत्वं भवति, वृद्धत्वं भवति चेत् छप्रत्ययः भवति, छप्रत्यये कृते गार्ग्य ईय इति जातम्। इदानीम् अकारस्य लोपे यकारस्य लोपे गार्गीय इति रूपं भवति, गार्गीयाः इति सिद्ध्यति इति तस्य आशयः। एवं तत्र प्रक्रिया वर्तते। अतः विवक्षिते इत्यस्य इदानीं प्रयोजनम् उक्तम्। यदि तत्र अजादौ प्राग्दीव्यतीये परे इति वदामः तर्हि गर्गाश्छात्राः इति रूपं स्यात्। यदि अजादौ प्राग्दीव्यतीये विवक्षिते इति वदामः तदा तु तत्र अलुक्, तर्हि गार्ग्य इत्यस्मात् छप्रत्यये गार्गीय इति रूपं भवति इति। तत्र विवक्षिते इत्यनेन गार्गीय इति रूपं, परे इत्यनेन गर्गा इति रूपम् इति तत्र अनिष्टं भवति। अतः विवक्षिते इति विषयसप्तमी स्वीकरणीया इति तस्य तात्पर्यम्। एतावत्। पुनः अग्रे अपि विचारः अस्ति, श्वः पुनः अनुवर्तयामः। अत्र दलप्रयोजनविचारः एव चलति, इतोपि किञ्चिदस्ति, श्वः पश्यामः। त्रयं नमस्कृत्य मुक्ति विभावे च विजातः सिद्धान्तप्रतिपद्यते। ओके। यथाग्निर्दाहिका
सर्वविद्यास्वरूपां शारदां प्रणमाम्यहम्। सा